Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Atha Panchamam Dasakam, that is cosmic evolution. Vyakta Vyaktamidam na kinchida bhavat prakruta prakshaye मायायां गुणसाम्य रुद्ध विकृतौ त्वय्या गतायां लयं नो मृत्युश्च तदा अमृतं च समभूत् नान्नो न रात्रेः स्थितिः तत्र एकस्त्वम् अशिष्यताः किल परानंद प्रकाशात्मना. व्यक्ता व्यक्तमिदं न किंचिद भवत् प्राकृत प्रक्षये मायायां गुणसाम्य रुद्ध विकृतौ त्वय्या गतायां लयं नो मृत्युश्च तदा अमृतं च समभूत् नान्नो न रात्रेः स्थितिः तत्र एकस्त्वम् अशिष्यताः किल परानंद प्रकाशात्मना. व्यक्तमिदं न किंचिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्या गतायां लयं नो मृत्युश्च तदा अमृतं च समभूत् नान्नो न रात्रेः स्थितिः तत्र एकस्त्वम् अशिष्यताः किल परानन्दप्रकाशात्मना. कालः कर्म गुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारतिम् एयुषि त्वयि तदा निर्लीनताम् आययुः तेषां नैव वदन्ति असत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगन प्रसून सदृशां भूयो भवेत् संभवः. कालः कर्म गुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारतिम् एयुषि त्वयि तदा निर्लीनताम् आययुः तेषां नैव वदन्ति असत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगन प्रसून सदृशां भूयो भवेत् संभवः. कालः कर्म गुणाश्च जीवनिवहाः विश्वं च कार्यं विभो
चिल्लीलारतिं येयुषि त्वयि तदा निर्लीनताम् आययुः तेषां नैव वदन्ति असत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्थकालविगतौ ईशां शिशुषात्मिकां विभ्राणे त्वयि शुशुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिः अखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्याः सहाय क्रियाम् एवं च द्विपरार्थकालविगतौ ईशां शिशुषात्मिकां विभ्राणे त्वयि शुशुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिः अखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्याः सहाय क्रियाम् एवं च द्विपरार्धकालविगतौ ईशां शिशुषात्मिकां विभ्राणे त्वयि शुशुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिः अखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्याः सहायक्रियाम् माया सन्निहितः अप्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बितो विविशिवान् जीवोऽपि नैवापरः कालादि प्रतिबोधितात भवता संचोदितं च स्वयं मायासा खलु बुद्धितत्त्वम् असृजत् योऽसौ महान् उच्यते माया सन्निहितः अप्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बितो विविशिवान् जीवोऽपि नैवापरः कालादि प्रतिबोधितात भवता संचोदितं च स्वयं मायासा खलु बुद्धितत्त्वम् असृजत् योऽसौ महान् उच्यते माया सन्निहितः अप्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बितो विविशिवान् जीवोऽपि नैवापरः कालादि प्रतिबोधितात भवता संचोदितं च स्वयं मायासा खलु बुद्धितत्त्वम् असृजत् योऽसौ महान् उच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्
सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पम् अहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकम् अहन्तत्वं महान् खलु असौ सम्पुष्टं त्रिगुणैः तमोति बहुलं विष्णो भवत्प्रेरणात् तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पम् अहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकम् अहन्तत्वं महान् खलु असौ सम्पुष्टं त्रिगुणैः तमोति बहुलं विष्णो भवत्प्रेरणात् तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पम् अहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकम् अहन्तत्वं महान् खलु असौ सम्पुष्टं त्रिगुणैः तमोति बहुलं विष्णो भवत्प्रेरणात् यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama
Rama, Rama Rama, Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.